श्रीगुप्तकुलदेवी पञ्जरस्तोत्रम्। श्रीदेव्युवाच कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम्। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं
वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम्। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी
भक्तानुग्रहकर्त्रीतां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षाप्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्रीतां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षाप्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्रीतां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत्
दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं
शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं
सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां
सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत्
तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं
पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम्। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम्। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं
तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं
वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम्। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं। गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं। आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां। ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं। रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं। यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां। गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते। भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते। कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां। या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी
भक्तानुग्रहकर्त्रीतां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्रीतां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्रीतां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत्
दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीम् आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं
शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं
सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते कुलदेवीं महाशक्तिं गुह्यरूपां सनातनीं वंशरक्षाकरीं देवीं वन्देऽहं भक्तवत्सलां या देवी कुलमध्ये तु नित्यं तिष्ठति रक्षिणी भक्तानुग्रहकर्त्री तां नमामि कुलपालिनीं गुप्तरूपेण या नित्यं पितृवंशं प्रपोषयेत् दोषदारिद्र्यसंहर्त्रीं वन्दे कुलनिवासिनीं आयुरारोग्यसम्पत्तिं पुत्रपौत्रप्रवर्धिनीं शत्रुबाधाहरां देवीं नमामि वरदां शिवां ग्रहपीडाभयच्छेत्रीं दुःखशोकविनाशिनीं सर्वमङ्गलदां देवीं वन्दे कुलसुहासिनीं रक्ताम्बरधरां देवीं नानालङ्कारभूषितां सिंहवाहां महाशक्तिं वन्दे कुलविलासिनीं यस्याः कृपाकटाक्षेण वंशे लक्ष्मीः स्थिरा भवेत् तां नमामि महादेवीं कुलदैवतपूजितां गुप्तपञ्जरमेतद्धि कुलदेव्याः प्रियं शुभं पठनाच्छ्रवणान्नित्यं सर्वरक्षा प्रजायते भक्त्या यः पठते नित्यं कुलदेव्याः स्तवं शुभं तस्य गेहे सदा शान्तिः कुलवृद्धिश्च जायते श्रीगुप्तकुलदेवी पञ्जरस्तोत्रं कुलदेव्यार्पणमस्तु।